आर्तवीर्यार्जुन नाम राजा बाहुसहस्रवान् तस्य स्मरण मात्रन रतं नष्टं च लभ्यते आर्तवीर्यहदध्वशीकृत वीर्यसितबली सहस्र बाहुशत्रुघ्न रक्तवास धनुर्धर रक्तदन्तात् रक्तमाल्य राजास्मपुरभीष्टद द्वादशैतानि नामानि कार्तवीर्यस्य य पठत् सम्पदस्तत्र जायन्त जनस्तत्र वशं गतः आनयत्याशु दूरस्थं क्षमनापयुतं प्रियं सहस्रबाहुं महितं सशनं सचापं भक्ताम्बरं विदिध रक्तकिरीटभूषं चरादि तुष्ट भयनाशन विष्टदन्तं ध्यायना महाबलविरुन्धित कार्तवीर्यं यस्य स्मरणमात्रन सर्वदुःखक्षय भवत् यन्नामानि महावीरश्चार्जुनः कृतवीर्यवान् तैहयाधिपतत् तत्रं सहसा वृत्तिकारितं वाचितार्थप्रदं ऋणं स्वराज्यं सुकृतं यदि इति श्री कार्तवीर्यार्जुन स्तोत्रद्वादश नामस्तोत्रं सम्पूर्णम्।